व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लान श्रीरमृतविशदैरञ्जनिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। तत्रादौ तनादिक्रियेभ्यः उः इति सूत्रविषये विचारः भवति। पूर्वदिने रुदादिभ्यः श्नम् इति सूत्रस्य व्याख्यानं सञ्जातम् आसीत्। तत्र एकं प्रयोजनं तत्र शितकर्णस्य दत्तम् आसीत् भाष्यकारेण। यदि श्नः ह्रस्वत्वं स्वरो न सिद्ध्यति वृणसे इति तत्र उदाहरणं दत्तम् आसीत्। तत्र एवमस्ति, यतो हि तत्र सूत्रं वर्तते, यत् सूत्रम् अत्र विचारितमस्ति तत्सूत्रं वर्तते तास्यनुदात्तेन गिदुपदेशा लसार्वधातुक मनुदात्तमन्हिङोः। यस्य तात्पर्यम् अस्ति यत् तासि अनुदाते गिदुपदेशात् लसार्वधातुकम् अनुदात्तम् भवति। यदा श्ना इत्यत्र शित्करणं क्रियते तदा अतुपदेशात् गिदुपदेशात् गिद अदुपदेशात् परः अत्र लकारः भवति, लादेशः भवति, लसात् तत्र अनुदात्तता सिद्ध्यति। चेत् अत्र शित्करणं न स्यात् तर्हि तत्र ङिद्वद्भावः न स्यात्। तदा तासनुदातेन ङिदुपदेशात् लसार्वधातुकमनुदात्तम् इति सूत्रेण स्वरः न सिद्ध्यति इति तात्पर्यमासीत्। पूर्वदिने तत्र अयं विषयः तत्र त्यक्तः आसीत् इति कृत्वा एतस्य व्याख्यानं साम्प्रतं क्रियते। अग्रे तत्र यः विचारः मध्ये समागतः तत्रैव यत् स्वरे दोषः इति आगतमासीत्। तस्मिन् एव विचारे विषये यत् समाधान विषये तत्र यद्देवं स्वरः कथम् इति विचारः तत्र सञ्जातः। तत्र उक्तमासीत् बहुलं पित् सार्वधातुकं छन्दसि सार्वधातुकस्य छन्दसि बहुलं पित्वं वक्तव्यं। पितश्चैव अपित्वं च, पित्वम् भवति अपित्वं भवति। यदा अपित्वं सुरुचि तदा गिद्वद्भावात् तत्र ङिदुपदेशात् ङित् अदुपदेशात् परं लसार्वधातुकं भवति, तस्य अनुदात्तता सिद्ध्यति। एवं रूपेण तत्र समाधानं भगवता भाष्यकारेण दत्तमासीत्। अद्य पुनः तनादिक्रियेभ्यः उः इति सूत्रविषये विचार्यते। तत्रादौ काशिकाकारस्य विचारः भवति। तनुविस्तारे इत्येवमादिभ्यः धातुभ्यः क्रियश्च उप्रत्ययः भवति। अर्थात् तनु प्रभृतयः ये धातवः वर्तन्ते तनादिगण पठिताः तेभ्यः धातुभ्यः अथ च
क्रिय धातोश्च उ प्रत्ययः भवति। अयम् उ प्रत्ययः शप विकरण प्रत्ययस्य अपवादः। तेन उ प्रत्यय कृते सति तनोति सनोति क्षणोति या क्षीणोति इत्यादि रूपाणि तत्र सिद्ध्यन्ते। क्रियः ग्रहणात् अत्र करोति इति भवति। अत्र प्रश्नः भवति यत् तनादिभ्यः उः इत्येव सूत्रं कथं नास्ति। तनादिक्रियेभ्यः उः इति सूत्रं कथं वर्तते। यः तनादिभ्यः उः कथनादेव क्री धातोः तनादिगणे पाठात् अत्र उ विकरण प्रत्ययस्य सिद्धिः स्यात्। पृथक्तया क्री धातोः ग्रहणस्य किं प्रयोजनम् इति प्रश्नः। अतएव अत्र काशिकाकारः कथयति तनादि पाठादेव उ प्रत्यय सिद्धे करोतेः उपादानं नियमार्थं वर्तते। किमर्थं? नियमार्थम्। यत् अन्यत् किमपि तनादिकार्यं न भवेत् इति कृत्वा तथा अत्र विचारः वर्तते। तेन किं भवति? यत् क्री धातोः पृथक्तया ग्रहणात् अन्यानि तनादिकार्याणि न भवन्ति। तनादिभ्यस्तथासो इति विभाषा सिचो लुग् न भवति। अर्थात वैकल्पिका सिच लुक् न भवति। नित्यः तत्र सिचः लुक् भवति। अकृत अकृथा इत्येव सिद्ध्यति। भिन्न स्वरूपं तस्य न भवति। अर्थात वैकल्पिक सिच लुकः प्रवृत्तिर्न भवति अपि नित्यः लुक् प्रवृत्तिर्भवति। एतत् पाठस्य अत्र आशय इत्थं काशिकाकारेण एतस्य अत्र संक्षेपेण व्याख्यानं विहितम्। भाष्यकारः अपि तथैव अत्र विचारयति। तथैव प्रश्नः करोतेः किमर्थं करोतेः पृथग्ग्रहणं न तनादिभ्य इत्येव सिद्धम्। अयमेव प्रश्नः अत्रापि वर्तते। यत्तनादिभ्यः उ इति कथनादेव करोति इत्यादि रूपाणां सिद्धिः स्यात्। तत् पृथक्तया क्रियग्रहणं किमर्थम् इति प्रश्नः। अन्यानि तनोत्यादि कार्याणि मा भुवन् इति। अर्थात अन्यानि यानि तनादिगण पठित धातून् उद्देश्य यानि कार्याणि विधीयन्ते तानि न भवन्ति इति कृत्वा क्रि इत्यस्य पृथक् पाठः अत्र स्वीकृतः वर्तते। कानि तानि कार्याणि? तदा उच्यते अनुनासिक लोपादि। तत्र अनुनासिक लोपादीनि यानि कार्याणि सन्ति तानि न भवन्ति। अत्र किं भवति यत् अत्र एवमपि कार्याणि सन्ति यत् अनुदात्तोपदेशाः ये धातवः सन्ति तानि कार्याणि अत्र प्राप्नुवन्ति। यथा अत्र कार्यं वर्तते तत्र किमस्ति तत्र कार्यं तथा भूतं तावदुच्यते। अत्र एकं सूत्रमस्ति। यत् सूत्रमत्र कार्यं करोति अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिक लोपो झलि किंगिति। अर्थात अत्र अनुनासिकान्तानाम् येषां तनादिगण पठितानां वन धातोश्च लोपः स्यात्
झलादौ किंगिति परे। अनुनासिकान्ताः ये धातवः अत्र तनादिगणे पठिताः सन्ति, अथ च वन धातुः यः वर्तते तस्य लोपः भवति झलादौ किति गित् प्रत्यय परे। तत्र तनोत्यादीनाम् इति कथनेन तनो तनादि गणे पठिताः ये धातवः अनुनासिकान्ताः सन्ति तत्र लोपस्य या स्थितिः वर्तते तत्रापि लोपस्य प्रसक्तिः स्यात्, सः लोपः अत्र न भवेत् इति कृत्वा एतस्य ज्ञापनस्य प्रयोजनं वर्तते। एतस्मिन् विषये अतीव विनोदेन भाष्यकारः समाददाति। दैवरक्ताः किंशुकाः, यदा कश्चन कथयति यत् ये किंशुक यानी किंशुक पुष्पाणि सन्ति तेषां रञ्जनार्थम् एतत् कार्यं करणीयम्, ते रक्ताः भवन्तु इति। किन्तु किंशुक पुष्पाणि प्रकृत्या एव रक्तानि सन्ति, तेषां रञ्जनार्थं कस्यापि आवश्यकता नास्ति। अतः अत्र भवतः कथनं वर्तते क्रियधातु विषये अनुनासिक लोपः न भवेत्। एतदर्थम् एतस्य पृथक् पाठः कृतः वर्तते। यतो तनोत्यादीनाम् अनुदात्तोपदेशेदानां तत्र लोपस्य प्राप्तिर्भवति। किन्तु अत्र किमस्ति, अत्र प्रकृत्यैव अनुनासिकत्वाभावः, अतः अत्र लोपस्य आवश्यकता नास्ति। दैवरक्ताः किंशुकाः, यथा तत्र किंशुक पुष्पाणां रञ्जनार्थस्य आवश्यकता नास्ति, स्वयमेव ते रक्ताः सन्ति, स्वयमेव देवेन अर्थात् प्रकृत्यैव ते रक्ताः तथा कृताः वर्तन्ते, तदर्थं न किमपि तत्र तस्य कृते आवश्यकता वर्तते कापि। तथैव अत्रापि अतएव अत्र भाष्यकारः कथते दैवरक्ताः किंशुकाः अनुनासिकाभावादेव अनुनासिकलोपः न भविष्यति। तर्हि किमर्थम् अत्र कार्यं वर्तते? इदं तर्हि तनादिकार्यं मा भूतनादिभ्यस्तथासोः, अर्थात् तनादिगण पठिताः ये धातवः सन्ति तेभ्यः तत्र त प्रत्यये थास् प्रत्यये त प्रत्यये थास् प्रत्यये च परे अत्र सिचः लुक् भवति लुङ् लकारे, तन्न भवेत् विकल्पैकवलिकः लुक् भवति, स न भवेत् मिथ्या लुक् स्यात्। एतदर्थम् अत्र एतस्य पाठः वर्तते इति एकः विचारः अत्र आगतः। अग्रे अत्र भाष्यकारः एतस्य विषये कथयति ननु च भवत्येवात्र ह्रस्वादङ्गादिति। अत्र वैकल्पिक लोपस्य आवश्यकता न वर्तते, यतो हि क्रि इति ह्रस्वं वर्तते, तस्य ह्रस्वस्य तथा सत्वात् ह्रस्वादङ्गात् इत्येव एव अत्र सिचः लुक् स्यात्। तदाभिद्य तथासो इत्यस्य प्राप्तिरेव नास्ति। उच्यते अत्र पृथक् पाठबलात् तेनैव यथा स्यात् अनेन मा भूत्, अर्थात् ह्रस्वादङ्गात् इत्यनेनैव तत्र सिचः लुक् स्यात्, तनाभिद्य तथासो इत्यनेन लुक् न स्यात्। एतदर्थं तस्य प्रयोजनं वर्तते। प्रश्नः भवति लोपः कार्यः अनेन वा भवतु तेन वा भवतु, कः विशेषः अत्र? किपुरत्र विशेषः? तेन वा सति अनेन वा सति लोपस्तु करणीयः एव। उच्यते तेन सस्य लोपस्य सिद्धत्वात् चिणभावः सिद्धः भवति। यदा तनादिभ्यस्तथासो इत्यनेन लोपः क्रियते सिचः, तदा लोपस्य सिद्धत्वात् चिणभावः अत्र सिद्धः स्यात्। अनेन पुनः से चिणभावो न स्यात्। अर्थात् अत्र यदा अत्र तत्र किं भवति, तनादिभ्यस्तथासोः इति सूत्रेण यदा सिचः लुक् भवति तर्हि चिणभावस्य आपत्तिः भवति।
किंतु यदा ह्रस्वादंगात् इत्यनेन भवति तदा चिणभावस्य आपत्तिर्न भवति। अनेनापि तदा उच्यते। एतत् समाधानं तु उचितं नास्ति। ह्रस्वादंगात् इति सूत्रेण सिचः लुकि कृतेपि अत्र चिणभावः सिद्धः भवति। अनेनापि सति सिद्धः चिणभावः। कथं? विभाषा लुक्, यदा न लुक् तदा सिज् लोप, तत्र सिज् लोपस्य असिद्धत्वात् चिणभावः वा भविष्यति। एवं अत्र विचारः भवति। पश्यन्तु तावत् तत्र किं मुख्यतया करणीयं वर्तते। अत्र यत् सूत्रं वर्तते तनादिभ्यस्तथासोः इति सूत्रस्य मुख्यार्थः कः इति तावत् पूर्वं विचार्यते। तत्र तनादिभ्यस्तथासोः इति यत् सूत्रम् अत्र वर्तते तस्य विषये अत्र उक्तमस्ति यत् तत्र इत्थं कथितं वर्तते तनादिभ्यस्तथासोः इति विषये यत् तनादेः सिचः वा लुक् स्यात् तथासु, अर्थात तनादिगण पठितेभ्यः धातुभ्यः विहितः यः सिच् तस्य विकल्पेन लुक् भवतु, नित्यं लुक् न भवेत्, विकल्पेन लुक् भवतु। एवं अत्र ह्रस्वादंगात् इति यत् सूत्रं वर्तते तस्य कः अर्थः यस्य विषये भाष्यकारः अत्र वदति तत्रापि तथैव चिन्तनं वर्तते। तत्सूत्रं कथयति यत् सिचः लोपः स्यात् झलि, झलि परे सिचः लुक् भवति इति अत्र उक्तं वर्तते। तो अत्र एवं कथितमस्ति अत्र ह्रस्वादंगात् इति सूत्रेण सिज् लोपस्य असिद्धत्वात् चिण् भावः सिद्ध्यति। यदा ह्रस्वादंगात् इति सूत्रेण सिज् भावः भवति तर्हि सिज् लोपस्य असिद्धत्वात् अत्र चिण्वद् भावः भवति, तेन त इत्यस्य चिण् रूपत्वेन लुक् भवति। यदा तनादिभ्यस्तथासो इति सूत्रेण लुक् भवति तदा अत्र चिण् भावः न भवति इति अत्र समाधानं भगवता भाष्यकारेण दत्तम्। अग्रे तत्र तस्य विषये भाष्यकारः वदति अनेनापि सति सिद्धश्चिण् भावः कथं विभाषालुक् यदा न लुक् तदा सिज् लोपः तत्सिज् लोपस्य सत्त्वात् चिण् भावो वा भविष्यति। अर्थात तत्र तनादिभ्यस्तथासो इति सूत्रेणापि यदा वयं तत्र लोपः क्रियते सिचः तदापि चिण् भावः सिद्धः भवति, यतो हि लुक् वैकल्पिकः वर्तते। यदा लुक् न भवति तदा सिच् लोपः, यदा सिच् लोपः तदा चिण्वद् भावः भवति। तत्र सिच् लोपस्य सिद्धत्वात् चिण्वद् भावः विकल्पेन भविष्यति। एवं अत्र समाधानं दत्तम्। अग्रे भाष्यकारः कथयति तनादित्वात् क्रियः सिद्धं सिज् लोपे च न दुष्यति चिण्वद्भावे न दोषः स्यात् सोऽपि लोपो प्रोक्त विभाषयः। तात्पर्यम् इदमेव वर्तते यत् अनेन वा सिज् लोपः स्यात् तेन वा सिज् लोपः स्यात् अत्र कश्चन दोषः नास्ति। अतः तनादिभ्यस्तथासोः इति सूत्रेणापि लोपे सति न कश्चन दोषः। तर्हि अत्र मुख्यं समाधानं किं भवेत्? अत्र
समाधानं किं स्यात् इति विषये अत्र चिन्तनं वर्तते। तत्र एतस्मिन् विषये अत्र विषये तत्र यह भाष्यकारः कथयति तनादित्वात् क्रिया सिद्ध। यद्यपि तनादित्वादेव क्रियः अत्र सिद्धि भवति, क्रिया पृथक् ग्रहणम् आवश्यकं न वर्तते। पुनः कदे सिज लोपे च न दुष्यति। सिज लोप विषये तत्र दोषः न भवति, चिणोद्भावेपि दोषः नास्ति। यतो हि सोपि तत्र चिणोद्भावः अपि वैकल्पिकः भवति एव रूपेण समाधानं दत्तम्। अर्थात् तत्र क्री इत्यस्य पृथक् ग्रहणम् आवश्यकं नास्ति। तस्य पृथक् ग्रहण विषये एतत् चिन्तनं पृथक्तया भगवता भाष्यकारेण समाहितम्। इत्थम् अत्र विचारः सञ्जातः। भाष्यकारः अग्रे धेन् कृण् व्यो रच इति सूत्र विषये चिन्तयति। काशिकाकारः अत्र कथयति अत्र धीवि धीवि जीवि इति धातवः प्रीणनार्थाः वर्तन्ते। क्रीवि धातु हिंसा करणयोः अर्थयोः वर्तते। इत्येवम् इत्येतयोः धातवोः उ प्रत्ययः भवति अकारश्चान्तादेशः। एवं अत्र धीवि धातुः, क्रीवि धातुः, हीवि धातुः, जीवि धातुः। अत्र धिन् कृण् व्यो रच इति सूत्रं किं करोति? धिन्वि धातु कृण्वि धातु अर्थात धीवि धातु क्रीवि धातु उभयोः धातोः किं भवति? अत्र शपं प्रवाद्य अत्र उ प्रत्ययः भवति। किन्तु किम अत्र धातुः यः वर्तते तस्य यः अन्त्यः वर्णः तस्य स्थाने अत्वं भवति, अकारश्चान्तादेशः। यथा अत्र धीवि धातुः वर्तते। धीवि धातोः अत्र नुमिसति धिन्व कृण्व इति रूपं जायते। धिन्व कृण्व इत्यत्र यः अन्त्यः वर्णः वर्तते व इति तस्य स्थाने अत्वं भवति अनेन सूत्रेण। तेन धी न क्री न इति जायते। उ प्रत्ययश्चात्र भवति। तेन धीन उ क्रीन उ इति भवति। अत्र अकारान्तादेशः उ प्रत्ययश्च संनियोगशिष्टः। अतः उभयोः सही प्राप्तिरत्र भवति। फलतः अत्र धीन उ कृण उ इत्यत्र अतो लोपः इति सूत्रेण अकारस्य लोपे सति धीन ऊति कृण ऊति गुणे सति धीनोति कृणोति इत्यादि रूपाणि भवन्ति। एवं अत्र विचारः काशिकाकारेण कृतः। अतो लोपस्य स्थाने उद्भावात् अत्र गुणः न भवति। अर्थात् उ इति आर्धातुकं प्रत्ययम् आदाय धिन घटकस्य इकारस्य कृण घटकस्य विकारस्य पुगन्त लघुपधस्य सूत्रेण गुणः न भवति। अतो लोपः इति सूत्रेण लुप्तस्य आकारस्य सद्भावेन ग्रहणात् इति विचारः अत्र काशिकाकारेण विहितः वर्तते। भाष्यकारः कथं विचार्यते तस्मिन् सूत्रे विचारयामः वयम्। भाष्यकारः तथैव चिन्तयति क्व अयम् अकारः श्रूयते। भवान् यस्य अकारस्य विधानम् अत्र धीवि धातोः कृवि धातोः क्रियते तस्य क्वचिदपि श्रवणं न भवति। तर्हि किमर्थम् अयम् अकारः क्रियते? मास्तु अकार विधानम् अत्र उच्यते न क्वचित् श्रूयते। लोपः अस्य भविष्यति। अतो लोप आर्धात् अर्थात अतो लोपः इति सूत्रेण तस्य लोपः भवति। तथैव प्रश्नः पुनः भवति यदि न कश्चित् श्रूयते
किमर्थम अयम उच्यते यदा अयम अकारः यत्र वर्तते तस्य क्वचिदपि श्रवणं नास्ति पृथक्तया कश्चनपि श्रवणं न करोति फलतः अत्र किमर्थम अयम उच्यते किमर्थम तस्य कथनं वर्तते उच्यते न लोपः इत्येव उच्येत केवलं लोपः इत्येव स्यात् लोपः भवति इत्येव सूत्रं स्यात् तो लोप इत्यस्य कथनं तत्र लोपः अत्र लोपः भवति इत्येव कथनीयं स्यात् उच्यते नैवं शक्यम् अत्र लोपः भवति इति न वक्तुं शक्यते यतोहि दिन किरणव्यो रच इति उच्यते अत्र अत्वं क्रियते तदर्थम् अत्र लोपः भवति अन्त्यस्य लोपः भवति इत्येव कथनीयं स्यात् उच्यते एतत् वक्तुं शक्यते नैवं शक्यं लोपे सति गुणः प्रसज्येत अत्ते पुनः सति अकार लोपस्थानात् गुणो न भविष्यति लोपः चेत् स्यात् तत्र गुणः प्रवृत्तिः स्यात् धिनोति इत्यस्य तत्र धोनोति इति रूपं स्यात् कर्णोति इति रूपं स्यात् कृणोति इति न स्यात् धिनोति इति न स्यात् अतः अत्र लोपः न कृतः वर्तते तदा उच्यते नैव शक्यं लोपे सति गुणः प्रसज्येत अत्ते सति पुनः आकारलोपस्थानात् गुणः न भविष्यति अत्र यदा लोपः क्रियते तर्हि लोपे सति गुणः प्रसज्येत अत्ते पुनः कृते आकारलोपस्थानात् गुणः न भविष्यति तदा उच्यते ननु च लोपेऽपि सति न धातु लोप आर्धातुके इति गुणस्य निषेधः स्यात् यतो हि आर्धातुके निमित्ते लोपे सह प्रतिषेधः न चैष आर्धातुक निमित्तः लोपः अतः आर्धातुक निमित्तस्य लोपस्य असत्वात् न भवति तदा उच्यते भवतूनाम् आर्धातुक निमित्तकः लोपः नास्ति लोपस्तु अस्ति तदपि किमर्थम् उच्यते तस्मिन् प्रत्याख्याते तस्मिन् प्रत्याख्याते गुणः स्यादेव यदा न धातुपार्धातुक इत्यस्य प्रत्याख्यानं स्वीक्रियते तस्य प्रत्याख्यानं सत्वात् अत्र तु गुणः स्यात् स न भवेत् अतएव तथा कृतः वर्तते तस्मात् अत्वं वक्तव्यम् एवम् अत्र विचारः सञ्जातः तस्य अग्रे तत्र विचारः भवति अथ किमर्थं नुम नुशक्तयोर्धिन् विकृणव्योर्ग्रहणं क्रियते अर्थात धातु धातु पाठे यह पठिता तत्र धी विक्रिवि इति पठिता न तु धिन् विक्रीणवि इति पठितः तर्हि किमर्थं नुम अनुशक्तयोः धिन् विक्रीणव्योः ग्रहणम् अर्थात नुमागम विशिष्टयोः धिन् विक्रीणवि इत्यनयोः ग्रहणं किमर्थं क्रियते न धी विक्रीवि इत्येव उच्येत तथा कथनं कथं नास्ति उच्यते धी विकृभ्योः इति यति उच्यमाने अत्वे कृते अनिष्टे देशे नुम प्रसज्य धी विकृभ्यो इत्थं तत्र उच्चार्यमाणे सति यदा अत्वं भवति तदा अनिष्ट देशे यत्र आवश्यकता नास्ति तथा तत्रापि किं स्यात् अत्र अनिष्टे नुम प्रसज्य अनिष्ट स्थले अर्थात अकारात् परः नुम स्यात् किन्तु तन्नोच्यते अतः तथा पाठः भवति प्रश्नः भवति इदम् इह सम्प्रदायः किं नुम क्रियताम् अत्वं वा नुम पूर्वं करणीयम् अत्वं वा करणीयम् प्रश्नः भवति भवतूनां यः विकल्पः भवता स्थापितः तो किमत्र कर्तव्यम् उच्यते परत्वात् नुम विधानं करणीयम् यतो हि अंतरंग परंतु प्रश्नः भवति कथं करणीयम् अत्वं कथं न करणीयम् यतो हि अत्वम् अंतरंगम् अत्वं यदा अत्वम् अंतरंगम् तदा नुम बहिरंगम् परत्वात् नुमागमात् अंतरंगत्वात् तत्र तथा स्वरूपं भवति प्रश्नः भवति कथम् अंतरंगत्वं का अंतरंगता प्रत्ययोत्पत्ति संयोगेन अत्वम् उच्यते अर्थात उ प्रत्यय संयोगेन अत्र अत्वम् अकारान्तादेशः भवति
उ प्रत्यये उत्पन्ने उ प्रत्यये प्रकृति प्रत्यय आश्रित्य अंगस्य अनुमागम अंगस्य तत्र अनुमागम उच्यते नुमपि अंतरंगः कथम वक्षत्येतत् नुम विधौ उपदेशिवद् वचनं प्रत्यय विध्यर्थम् इति। अत्र किमस्ति अत्र प्रश्नः भवति यदि नुम बहिरंगः सः जनः तत्र एवं तत्र उच्यते नुम तत्र अंतरंगत्वम अत्वम कातरंगता प्रत्योत्पत्ति संयोगेन अत्वम उचित उपन्ने प्रत्यय प्रकृति प्रत्यय आश्रित्य अंगस्य नुमागमः अतः नुमः बहिरंगत्वम वर्तते उच्यते नुमः अपि अंतरंगः कथम अंतरंगः नुम वर्तते तो वक्षत्ते तदग्रे तस्य विचारः भविष्यति यत् नुम विधानम नुम विधौ उपदेशिवद् वचनं प्रत्यय विध्यर्थम् नुम विधौ तत्र उपदेशिवद् वचनं भवति प्रत्यय विध्यर्थम् उभयोः अंतरंग परत्वानुमागम यदा उभयोः अंतरंगता भवति तर्हि अत्र परत्वात् अनुमागमः भवति तस्मात् धिन्विक्रीण्व्यो रीति तत्र धीविक्रीव्यो रीत्य वक्तव्यम् धिन्विक्रीण्वि इति न वक्तव्यम् एवं भाष्यकारः एतस्मिन् विषये स्वीयं समाधानम् अत्र प्रस्तुतवान् एवं विचारः अत्र एतस्य सूत्रस्य अत्र समागतः अग्रे विचारः वर्तते तत्र सूत्रं भवति हलः श्नः शानझौ इति सूत्रम् एतस्य व्याख्यानं काशिकाकारः विदधाति हलः परस्य श्ना प्रत्ययस्य शानजादेशः भवति हौ परतः मुषाण पुषाण अर्थात हलः उत्तरस्य श्ना प्रत्ययस्य शानच इति आदेशः भवति तत्र हि इति परे अर्थात शेर्ह्य पिच्च इति सूत्रेण विहितः यः हि इति आदेशः तस्मिन् परे अत्र श्नः शानच इति आदेशः भवति हलाश्च शानजौ इति सूत्रेण एवं अग्रे तत्र भाष्यकारः काशिकाकारः अत्र व्याख्यानं कुर्वन् कथयति हल इति किम् हलाश्ना शानज हल इत्यस्य कथनस्य का आवश्यकता उच्यते क्रीणीः व्रीणीः इत्यत्र हलन्तात् परः वर्तते हलः परः नास्ति अत्र तथा न कृतवान् वर्तते एवं अत्र हौ इति कथनस्य का आवश्यकता वर्तते तो यत्र हौ इति स्वरूपं नास्ति तत्र एतत् चिन्तनमस्ति हौ इति किं मुष्णाति अत्र ति परिवर्तते हि इति परिणास्य यतः एतसूत्रं तत्र श्नः इति स्थानि निर्देशः आदेश प्रत्यार्थः श्नः इति तत्र षष्ठी वर्तते किमर्थं स्थान निर्देशः वर्तते आदेश संप्रत्ययार्थम् आदेशस्य विधानाय अत्र षष्ठी वर्तते इतरथा हि प्रत्ययान्तरमेव सर्व विषयं विज्ञायेत अन्यथा करणे तत्र प्रत्ययान्तरमेव सर्व विषयं विज्ञायेत एतत् प्रत्ययः न अयं प्रत्ययः एतस्य न स्यात् न भवितुमर्हति एवं कश्चन विचारः काशिकाकारेण अत्र विहितः वर्तते अत्र भाष्यकारः एतस्मिन् सूत्रे किं चिन्तयति तावत् विचारयामः अत्र भाष्यकारः कथयति प्रश्नः एव तादृशः भवति हलः श्नः शानझौ इति सूत्रे शानच् इत्यत्र यः शकारः वर्तते तस्य किं प्रयोजनम् भाष्यकारः कथयति षित् सार्वधातुकम् इति सार्वधातु संज्ञा सार्वधातुकमपि लिङ्गित्वं किङिति चेत् गुणः प्रतिषेधः यथा स्यात् कुषाण पुषाणि तात्पर्यम् इत्थं वर्तते कुश धातुः वर्तते तस्मात् लोट लकारः कुश तत्र लोट लकारे सति तत्र मध्यम पुरुषैक वचने अत्र सिप् प्रत्ययः भवति कुशसी कुशसी सी इत्यस्य स्थाने
सेर्ह्य पिच् इति सूत्रेण हि इति आदेशः भवति। तेन पुषसि पुषहि इति जायते। अत्र क्रादिभ्यः श्न इति सूत्रेण श्न प्रत्ययः भवति। यतो हि क्रादिगणे अनयोः धातोः पाठः वर्तते। तेन पुषस्न हि इति भवति। अनुबन्धलोपे सति अत्र पूनाहि इत्यवस्थायां हलः श्नः शानच्छौ इति सूत्रेण हलः पुषषकारात् परस्य श्न इत्यस्य स्थाने शानच् इति आदेशः भवति। तत्र शानच् इति सकारसत्वात् तत्र सार्वधातुक संज्ञा भवति। सार्वधातुक ङिद्वद्भावो भवति। ङिद्वद्भावस्य अत्र सत्वात् अत्र तस्मिन् परे पुगन्तलूर्धसूत्रेण पुष इत्यत्र उकारस्य अत्र गुणः न भवति इति विचारः भगवतः भाष्यकारस्य वर्तते। षित् सार्वधातुकं सार्वधातुक संज्ञा सार्वधातुक इति ङित्वं ङीति गुणप्रतिषेधः यथा स्यात् कुषाण इत्यरूपेण पठितवान्। एतस्य विषये अत्र भाष्यकारः चिन्तयन् कथयति अत उत्तरं पठति श्नाविकारस्य षित्करणानर्थक्यं स्थानिवत्वात्। श्ना स्थाने यः अत्र शानच् इति आदेशः भवति तत् षित्करणस्य आवश्यकता नास्ति, अनर्थकं वर्तते। कथं? यतो श्ना स्थाने शानच् इति आदेशः भवति। तो यथा श्नानिष्ठः यः प्रत्ययत्वधर्मः सः प्रत्ययत्वधर्मः अत्र स्थानिद्भावेन स्थाप्यते, तथैव स्नानिष्ठः यः षित्वधर्मः वर्तते सोऽपि धर्मः अत्र अतिदिश्यते। शानचि एव तेन षित्वमपि तत्र स्यात्। एवमेव तस्य रूपस्यापि स्थितिः स्यात्। अतः अत्र पुनः यदा षित्वधर्मः स्वयमेव आयाति पुनः षित्करणस्य आवश्यकता नास्ति कथनस्य आशयः। श्नाविकारस्य अनर्थकं किं कारणं? स्थानिवत्वात्। षितः अयम् आदेशः स्थानिद्वा षित् भविष्यति। षितः स्थाने आदेशः षित् स्यात्। उच्यते अर्थवत्तु ज्ञापकं सार्वधातुकादेशे अनुबन्धस्य अनुबन्धास्थानिवत्वस्य। अर्थात अर्थवत्तु स्नाविकारस्य षित्करणं स्नाविकारस्य विकरणस्य स्थाने यत् षित्करणं वर्तते तत्तु अर्थवत् वर्तते। अर्थात कमपि एकम् उद्दिश्य अत्र तथा विहितं वर्तते तात्पर्यः। फलतः अतएव अर्थवत्व स्नाविकार षित्करणं कोऽर्थः? ज्ञापनार्थः वर्तते। कथं ज्ञाप्यते? किं ज्ञाप्यते? तत्र एतद् ज्ञापयति आचार्यः सार्वधातुकादेशे अनुबन्धः न स्थानिवत् भवन्ति। अर्थात् सार्वधातुकोपदेशे यत्र कुत्रापि स्वरूपस्य स्थितिः वर्तते तत्र किं भवति? सार्वधातुकादेशे अनुबन्धः न स्थानिवत् भवन्ति, अनुबन्धः स्थानिवत्वं न लभन्ते। एवं रूपेण अत्र समाधानं तादृशं कृतं वर्तते। अग्रे अत्र पुनः विचारः भवति। किम् एतस्य ज्ञापने प्रयोजनम्? एतस्य ज्ञापनस्य मुख्यं प्रयोजनं किं वर्तते? उच्यते हेः पित्वं न प्रतिषेधः। अत्र हेः पित्वस्य प्रतिषेधः न करणीयः भवति। यदा हि अत्र किं भवति? सेर्हि अपि च लोटा सेर्हि स्यात् सः अपित् च। अत्र हेः पित्वं न प्रतिषेध्यं स्यात्। सार्वधातुकादेशे अनुबन्धः स्थानिवत् न भवन्ति। यदा स्थानिवत् न भवन्ति तर्हि चेत् एतत् ज्ञापनं न स्यात्। तर्हि यः आदेशः वर्तते तत्र
अपित्वं तत्र अपित्वं सवितु हि तत् आदेशः तु पित् नास्ति। तो सार्वधातुकादेशानुबन्धः स्थानिवत् यदा न भवन्ति तर्हि स्थानिद्भावेन पित्वं हि इत्यत्र नागच्छेत्। यदा रागे स्वयमेव अपित्वं वर्तते तर्हि तत्र अपित् विधानार्थम् अपित् ग्रहणं किमर्थम्? तो अत्र हे पित्वस्य यत् प्रतिषेधः वर्तते सः प्रतिषेधः अपित् इति न भवेत्। सेर्ह्या पिच्च इति तत् व्यर्थीभूय अत्र कल्पयति यत् पितः अयम् आदेशः स्थानिद्वात् पित् स्यात्। पितः अयम् स्थानिद्वात् स्यात् सार्वधातुकादेशे अनुबन्धः न स्थानिद्भवन्ति अनायं पित्वत् भविष्यति। अत्र चिन्तनं जातं स्थानिद्भावेन तत्र किं भवति? तो स्थानिद्भावेन अत्र पित्वं न स्यात्। यदा पित्वं न स्यात् तदा स्वयमेव पित्वं स्यात्। पुनः पित्ग्रहणं यत् कृतं वर्तते तेन ज्ञायते सार्वधातुकादेशे अनुबन्धः स्थानिवत् न भवन्ति। यदा न भवन्ति तदा अत्र अपित्वं स्यात्। यदा अपित्वं तत्र तदा अपित्वं स्यात् तो नायं पित् भविष्यति पिता भविष्यति। तातङ् च ङकारः नोच्चार्यः। अत्र तातङ् यः ङकारः सोऽपि नोच्चार्यः। पितः अयम् आदेशः स्थानिद्वात् पित् स्यात् सार्वधातुकादेशे अनुबन्धः न स्थानिभवन्ति नार्थः पित् तत्र नायं तत्र पित् भविष्यति। अत्र पित् न भविष्यति। एवं रूपेण अत्र अतीव चिन्तनं वर्तते। एतस्य विषये वयं श्वः सम्यक्तया एतस्य व्याख्यानं कुर्मः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।